Tam prasuptam sanjeevayati akhila shakti dharasvadhamna anyamuscha hasta charana shravanatvagadin pranan namo bhagavate purushaya tubhyam ya satsam skriti sampradaya janani ya sarva vidya prasuhu ya deshasya Janasya sarva vachasancha aikya pradhanodyata ya vedopanishat puranachaya satkavya shriya rajate sabhashadyusadam sada vijayatam achandratararunam Ratnakaradhautapadam Himalaya kiritinim Brahmarajarshi ratnadhyam Vande Bharatamataram Samudravasane Devi Parvatastana mandale Vishnupatni namastubhyam Padasparsham kshamaswame Yaha Paramatma Asmakam Sakalavitha Buddhihi Prerayati Sarvani Indriyani Pravartayati Tasya Paramatmanaha Sreshtham Tejaha Dhyatva Aham Asmin Satsange Kinchit Vaktum Ichhami Asmabhihi Vaktavyamva Kartavyamva Dvayamasti Vaktavyam va kartavyam vasti. Vaktavyam va kartavyam va. Huh? Na vaktavyam. Vaktavyam kartavyam api. Ataha kim vaktavyam kim avaktavyam na janima. Ataha vayam kim vaktavyam kim na vaktavyam iti atra shibire vayam jnatavantaha. Kim kartavyam Kim nakartavyam iti na janimah. Kintu atra shivire? Kim janimah? Mama bhasha jnayate va na jnayate? Jnayate? Mukhe na jnayate va? Swara na jnayate va? Uchai swara na jnayate va? Sarvaihi jnayate. Maune na jnayate va? Atra Amerika janaha bahu mauna priya. Aham bahubhisaha bhashanam krutavan. Aparichita janaha api evam kuruvati. Nutanaha api evam kuruvati. Netrabhyam bhashanam adhikam kuruvati. Evam talubhyam api bhashanam kuruvati. Samanitaha mukham evam bhavati. Ichet bhashanam. Ataha Kim bhashanam iti maya sammyak jnatam atra. Smita purva abhibhashi iti ramayane asti. Anantaram nasti kintu smita purva abhiparyantam asti. Atra ramasya lakshanam smita purva abhibhashanam nasti. Kevalam parichita janaha api milati tarhi. Evam. Kintu atra vayam bhashanam kartum agata. Anyatra maunam tapaha damaha indriya nigraha sarvam tanyatra. Karyalaye maunam. Gruheshu maunam. Balakaha ekatra kridanti. Kridanti namakim tatra pashyanti. Ekam sadhanam grihitva pashyanti. Tadeva, tatra te hasanti tarhi, parshve janaha kopina labhyate. Evam, mataraha swakariya gacchanti, pitaraha api swakariya gacchanti, tayoha api parasparam bhashanartham samayaha na labhyate. Ekaikavaram, pituhu agamanantaram ghanta dvayanantaram mata bhavati, mata gacchati, matuhu agamanantaram ghanta chatushtayanantaram pita gacchati. Kada kaha, putraha kada asti, putri kathamasti, tyapi vayam jnatum na shakrum. Ataha,
Bhavantaha Bahu Parishramam Kurvantaha Santi, that's Saran Kimartha Madami today. Bhavantaha Bahu Parishramam Kurtva Etadrisha Samaveshu Melantaha Santi. Hindu Swayam Sevaka Sangha Karyalaya Shwapyaham Drishtavan Bahu Prayatram Kurtva Tatragachanta Santi. Ataha Etadrisha Prayatna Shilanam Bhavatam Darsanena Bhavatam Sangena Cha Aham Amaruka, Amaruka Pradeshamiti Chintitavan, Maruka Pradeshamiti Chintitavan, Maruka Nama Marubhumi, Marubhumi Pradeshaha Itina, Yeshaha Amarubhumi Itiasti, Na Marubhumi, Amaranam Bhumi, Tatra Bharata Deshe Tahavai Magata, Bharata Deshaha Karma Bhumi, Yajna Bhumi, Tapo Bhumi, Iti Sarvamasti. Into Tatra Nama Asti, Atra Kriya Asti. Atra Tapo Bhumi Ityukte Sarve Api Tapaha Kurvanti. Anyena Saha Bhashanam Nakrutva Swakaryam Sangatyam. Puna Anya Karyartham Anyaha Gacchati Evam Riya. Prayanam Nirantaram Kurvanti. Kimartham Prayanam, Kiyadduram Prayanam, Katham Prayanam Iti Api Vayam Najanimaha Gacchantaya Bhavanti. Margam Naprushtva Gacchanti. Eka Darshika Bhavanti, Marga Darshika. Sayava Margadarshika Bhavati Margya Janan Vayam Prashtum Shaknumaha Bharate Deshe Atra Janan Prashtum Api Na Shaknumaha Evam Vayam Yada Gacchamaha Tada Api Maunerayva Sayava Rodhanam Karoti Evam Gacchatu Parishya Tatra Nagacchatu Tatra Nagacchatu Harshya Dichchatu Tatra Anantra Margaha Nasti Vayam Vakra Margena Gacchamaha Tari Yantrameva Bodhayati Yantrameva Shikshayati Yantrameva Alochanam Karayati Yantrameva Ante maranam api yantram. Iti vayam tadrusha kashta anubhavam prapnuvantaha api atra etadrusha samaveseshu ativa shikti sanghatanam kartum vayam atra shikti ghatanam sanghatanam api kartum vayam atra ekam karyam kartum agataha. Karyam kartum agataha va kevalam bhashanam jnatum agataha va idani vadam. Dvayam api va? Dvayam iti adhikam ke ichanti. Bhashanam. Bhashanam kati janaha ichanti hastam chudan. Idanim bhashanam. Tadanantaram karyam. Bhavatu idanim bhashanam kati janaha. Kati janaha kurvanti bhashanam. Te idanim kurvanti eva. Kurvanti na kurvanti. Vahyam kurvanti. Karot. Anantaram karoti. Ataha, vayam bhashanam kurmaha va na kurmaha? Kurmaha. Idanim, vartamana kale, bhashanam kurvantaha smaha astam kshipantu? Tamam, na kurvanti. Bahava. Tadapi jnayate. Artham janaha kurvanti, artham janaha na. Vayam karyam kurmaha iti yasanti te astam kshipantu? Karyam api artham janaha na kurvanti. Idanim dvayam kartavyam. Ataha bhavatam vinodartham ekam laghu gītam vadam. Astuva? Vayam samskritasya krite. Vayam samskritasya krite. Kimapi kim na karavama. Kimapi kim na karavama. Vayam samskritasya krite. Vayam samskritasya krite. Kimapi kim na karavama. Kimapi kim na karavama. Sanghatita shaktya Swayam sanghatita shaktya Siddhi matra rajayama Siddhi matra rajayama Swayam sanghatita shaktya Swayam sanghatita shaktya Siddhi matra rajayama Siddhi matra rajayama Swayam samskritasya krite Swayam samskritasya krite Kimapi kim na karavama Kimapi kim na karavama Prashna Samadhanam kim? Chintanam, chintayama Shravanam sambhashanam Shravanam sambhashanam Samskrite nirantaram Samskrite nirantaram Shravanam sambhashanam Shravanam sambhashanam Samskrite nirantaram Samskrite
सह मित्रैः सह सर्वदापि श्रवणं संभाषणं संस्कृते निरन्तरम् सर्वदापि स्वाध्यायः सद्रचनम् सत्कवित्वमपि मननम् संस्कृत इति निःश्रेणीम् समारुह्य विलसाम संस्कृतस्य कृते किमपि किं न करवाम स्वयं संघटितशक्त्या सिद्धिमत्र रचयाम वयं संस्कृतस्य कृते सम्यगस्ति वा संस्कृतस्य कृते भाषणं सम्यक् भवति भाषणम् अतः भाषणं कर्तुं गानं गानं कर्तुं न अतः वयं प्रति अत्रैव प्रातः महोदयः उक्तवान् पद्मकुमार महोदयः निश्चयेन संस्कृतेन वदामः इति सर्वेपि उक्तवन्तः निश्चयेन संस्कृते न उक्तवन्तः बहवः अतः यत् दिनत्रयमेव वयं बन्धे स्थातुं न शक्नुमः अन्यत्र कथं वा वयं धैर्येण इदानीं परस्परं मित्राणि स्मः परस्परं बन्धवः स्मः परस्परं संस्कृतबन्धवश्च स्मः यदि भाषणं न कुर्मः तर्हि अत्र कदा कुर्मः कथं कुर्मः कुत्र कुर्मः जनाः न लभ्यन्ते मित्राणि न लभ्यन्ते एक एव अस्मि अहम् एका एव अस्मि कैसा भाषणं करोमि इति चिन्ता बहु भवति अतः वयं सर्वेपि निरन्तरं चलवाणीद्वारा भाषणं कुर्मः अन्यभाषणं कुर्मः प्रथमं हरिः ओम् इति वदामः हरिः ओम् इति भाषणं भवति वा केवलं स्वागतं भवति वा किं भवति स्वागतं भवति न तु भाषणं भवति अतः कुशलं वा इति प्रथमं प्रश्नः कर्तव्यः अन्यजनानां कृते वयं भाषणं कुर्मः किन्तु अस्माकं कृतेपि भाषणं कुर्मः अन्यद्वारा अस्माकम् उपयोगः अस्माकं द्वारा अन्येषाम् उपयोगः भवेत् वा न वा भाषणेन लघु उपयोगः कः इत्युक्ते संस्कृतसंस्कारः एषः संस्कृतेन भाषति इति जनाः अवगच्छेयुर्वा नावगच्छेयुर्वा अवगच्छेयुर्वा एषः संस्कृतं जानाति इति अन्यः अवगच्छेत् वा नावगच्छेत् वा भारतीयाः अवगच्छेयुर्वा अत्र अमेरिकाजनाः अपि अवगच्छेयुर्वा सर्वेपि अवगच्छेयुर्वा तर्हि तैः सह भाषणसमये किं कुर्वन्ति कुर्मः अतः एकं वाक्यं पदद्वयं प्रमादादिव अरे अरे हा भवान् कः कुतः भाषणं करोति इति वक्तव्यं प्रथमम् अनन्तरं ओ सः मायायां पतति अहं भवता सह एव मिस्टर् डियागो महोदय भवान् कुशली वा इति पृच्छतु स्यान्डियागो अस्ति खलु अतः तद् एवं रीत्या तस्य नाम डियागो भवेत् अतः डियागो महोदय कुशलं वा इति पृच्छतु प्रथमम् आङ्ग्लजनः एव यदि एवं भाषणं कुर्मः तर्हि अस्माकं प्रचारः भवति भारतदेशे वयम् अमेरिकायाः प्रचारं बहु कुर्मः अमेरिकायां बहु धनं लभ्यते वा न लभ्यते बहु धनं लभ्यते सर्वं लभ्यते एवं तत्र अक्षराण्यपि मातृभाषा अक्षराणि त्यक्तवन्तः इदानीम् अहम् इदमिदानीमेव आन्ध्रप्रदेशसर्वकारः एवं त्रिलिङ्गाणाप्रभुत्वसर्वकारः एवं गोवासर्वकारः अपि प्रथमभाषा मास्तु द्वितीयभाषा अपि मास्तु
मातृभाषा मास्तु आङ्ग्लमाध्यमेनैव पाठनं भवतु इति निर्णयं स्वीकृतवन्तः. अनन्तरं तेलुगुभाषायाः कृते मातृदिनोत्सवः इति तिलतर्पणं कृतवन्तः. एकदिनं मातृभाषा कृते, नित्यम् आङ्ग्लभाषा कृते. पश्यन्तु भवन्तः सर्वेपि आगताः अत्र इति कृत्वा भवतामुपरि प्रेम्णा ते मम पुत्रः, मम पुत्री, मम बन्धवः, मम सर्वजनाः सर्वेपि अमेरिकायां सन्ति, अतः मया अमेरिकाभाषया भाषणं कर्तव्यं. मम पुत्रः अपि अमेरिकां गच्छेत्, मम पौत्री अपि अमेरिकां गच्छतु, दौहित्रः, दौहित्री सर्वेपि तत्रैव जीवनं भवति. अत्र जीवनं नास्ति. जीवनम् इत्युक्ते तत्रैव सुखजीवनं, प्रयाणे जीवनं, मार्गे जीवनं, क्षणमपि विश्रान्तिः न भवति, किमपि कार्यं न भवति इति वयं निरन्तरं चिन्तनं कुर्मः. कुत्र? भारते देशे. किन्तु एवं भारते देशे चिन्तयामः, अत्र अहम् आगत्य आश्चर्यं प्राप्तवान्, भवन्तः भारतदेशस्य कृते भवन्तः चिन्तनं कुर्वन्ति. करतालध्वनिः अत्र न कर्तव्यः इति मन्ये, अतः न कुर्वन्ति. किन्तु अत्र वयं भारतदेशस्य विषये वयमत्र आलोचनं कुर्मः. अतः वयं भारतभाषायाः कृते, भारतमातृभाषा कृते वयं प्रयत्नं कुर्मः. सा मातृभाषा सर्वेषाम्, अत्र गुजरातीजनाः भवन्ति, एवं तेलुगुजनाः भवन्ति, महाराष्ट्रजनाः भवन्ति, कर्णाटकजनाः भवन्ति, तमिळजनाः भवन्ति, केरळजनाः भवन्ति, बहुजनाः भवन्ति. किन्तु वयं सर्वेपि एकभूताः. तत्र चेत् भिन्नभिन्नभेदान् वयं प्राप्नुमः. तमिळजनानां बहु कोपः भवति इति तेलुगुजनाः चिन्तयन्ति. तेलुगुजनानां बहु मूर्खत्वम् अस्ति इति तमिळजनाः चिन्तयन्ति. किन्तु अत्र वयं सर्वेपि भारतदेशभाषा एका भाषा, संस्कृतभाषा इति वयं व्रतं स्वीकृत्य दिनत्रयम् उपवासं कृत्वा, नाम आङ्ग्लभाषा उपवासं कृत्वा वयमत्र आङ्ग्लभाषा त्यागं कृत्वा वयं संस्कृतभारतभाषायाः कृते प्रयत्नं कुर्मः इत्युक्ते अस्माकं व्रतं वा अव्रतं वा? गणेशचतुर्थी वास्तवी एषा भवति वा केवलं पूजामात्रं भवति वा? गणपतेः प्रियं कार्यं मौनम् एतदेव भवति वा? मौनं भवति वा? नाम परस्यप्रभृति वयं त्यजामः इति ज्ञायते अनेन. एवं परस्यप्रभृति अनन्तरं त्यजामः वा? वयं संस्कृतस्य कृते किमपि किं न करवामः. स्वयं सङ्घटितशक्त्या सिद्धिमत्र रचयामः. किन्तु अत्रापि मम भूमिरियं भारति. एषा एव भारती भूमिः, भारता भूमिः एषा एव. कारणं ज्ञानार्थं प्रयत्नं कुर्वती अस्ति एषा भूमिः. भवन्तः सर्वेपि भाषार्थं प्रयत्नं कुर्वन्तः सन्ति. अत्र सर्वेपि वयं भारताः स्मः. अतः भूमिरियं भारती. इदानीं सा जन्मदायिनी जननी. अस्माकं सर्वेषां माता तत्रैव प्रायशः जन्म प्राप्तवती. अस्माकमपि जन्म तत्रैव दत्तवती. केषाञ्चन युवकानां, युवतीनां जन्म अत्र दत्तवती अस्माकं माता. किन्तु अस्माकं सर्वेषामपि माता तत्र अस्ति वा अत्र अस्ति वा? अधिकानां तत्र अस्ति. अतः जन्मदायिनी जननी. इदानीं भारती अत्र अस्ति, जन्मदायिनी जननी तत्र अस्ति. भूमिरियं भारती. जन्मदायिनी जननी. संस्कृतिरपि संस्कृतं चतस्रो हि मातरः. चतस्रः मातरः सन्ति वा खलु अस्माकं? संस्कृतिरपि एका माता. संस्कृतेः परिरक्षणम् आवश्यकं वा न आवश्यकम्? इत्येव खलु तपनम् अस्माकं नित्यं प्रतिदिनम्. अत्र अहम् एकं महोदयं दृष्टवान्, सः
अत्र जन्म प्राप्यापि अत्र पुत्री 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 पुत्रौ प्रसूयापि स्वपुत्री पुत्रौ अत्र न पठताम अत्र न वर्धेताम इति भारत देशे पाठयितुम् इच्छति तादृश जनाः अपि अत्र सन्ति केचन जनाः तत्र जन्म प्राप्यापि अत्रैव जन्म भवतु नो चेत् धन जन्म न भवति दरिद्र जन्म भवति इत्यपि चिन्तयन्तः सन्ति अतः एतादृश जनाः सन्ति किन्तु वयं सर्वेपि किमर्थम् आगताः यत्र कुत्रचिदपि जन्म भवतु संस्कृतिः आवश्यकी वा न वा इति वयं चिन्तयामः अतः संस्कृतिः अपि एका माता भवति वा न भवति वा अस्माकं परम्परायाः रक्षणार्थं संस्कृतिः माता भवति भूमिरियं भारती भूमिरियं भारती जन्मदायिनी जननी जन्मदायिनी जननी संस्कृतिरपि संस्कृतम् संस्कृतिरपि संस्कृतम् संस्कृतमपि भाषा सापि माता प्रथमं शब्दः उत्पन्नः वा प्रथमं अर्थः उत्पन्नः वा अमेरिका जन्म अमेरिका जनानां सर्वेषां प्रथमं नाम उत्पन्नं भवति तदनन्तरं पुत्रः उत्पन्नः भवति न भवति वा सत्यमेव खलु अतः प्रथमं शब्दः अनन्तरम् अर्थः वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरो वन्दे पार्वती परमेश्वरौ इति वयं चिन्तयामः अतः शब्दशक्तिः प्रथमा वा अर्थशक्तिः प्रथमा वा शब्दशक्तिः अधिका वा अर्थशक्तिः अधिका किन्तु वयं शब्दशक्तिः अधिका इति नमस्कारं कुर्मः अर्थशक्तेः पूर्णदास्यं कुर्मः अतः भूमिरियं भारती भूमिरियं भारती जन्मदायिनी जननी जन्मदायिनी जननी संस्कृतिरपि संस्कृतम् संस्कृतिरपि संस्कृतम् चतस्रो हि मातरः चतस्रो हि मातरः भारतीय साहिती भारतीय साहिती सनातनी सदातनी प्रसारकाः संस्कृतस्य माध्यमतः वयं संस्कृतस्य कृते किमपि किं न करवामः अतः वयं संस्कृतसम्भाषणं कर्तुम् आगताः संस्कृतेन सम्भाषणं कुर्मः वा न वा अत्र आगमनानन्तरम् अहमत्र किमर्थमागतः इति जानन्ति वा एकः महोदयः वा द्वौ महोदयौ वा त्रयः महोदयाः वा न्यायशास्त्रं पठितुम् इच्छामः इति कृत्वा माम् आहूतवन्तः अतः अहम् आगतवान् किन्तु सौभाग्यवशात् भवतां सर्वेषां केवलं ते त्रयः एव महोदयाः न अत्र भवन्तः सर्वेपि इदानीं रुचिवर्गे प्रथमं किं भवति रुचिः न्यायरुचिः अस्ति बुभुत्सितैः काव्यरसो बुभुक्षितैः काव्यरसो पिपासुभिः काव्यरसो न पीयते बुभुक्षितैः व्याकरणं न भुज्यते इति एकम् आभाणकमस्ति पिपासुभिः काव्यरसो न पीयते इति अस्ति विभाणकं किन्तु किमर्थम् एतद् व्याकरणं किमर्थं काव्यम् इत्युक्ते बहवः काव्यस्य प्रशंसां एवं व्याकरणस्य प्रशंसां कृतवन्तः किन्तु न्यायशास्त्रस्य प्रशंसाम् अधिकां न कृतवन्तः बहवः न्यायशास्त्रस्य निन्दनं कृतवन्तः एतत् सर्वदा घटः पटः कुड्यं कुशूलम् एतत् सर्वं किमर्थम् इति न्यायशास्त्रस्य निन्दां कृतवन्तः किन्तु तस्य न्यायस्य शास्त्रस्य अध्ययनार्थमत्र पञ्चविंशतिः जनाः सन्ति अतः एतत् उत्तमस्थानं वा न वा अहं द्वौ त्रयः इति अहं चिन्तितवान् किन्तु अत्र बहवः वयं न्यायं पठामः इति न्यायरसास्वादनं कृतवन्तः महोदयः अत्रैव अस्ति सः प्रत्यक्षम् उक्तवान् भवता सह एवं श्रवणेन अहम् अतीव आनन्दं प्राप्नोमि इति सः उक्तवान् नाम उदाहरणतया वदामि
नाम सर्वेपि वदन्तु इति न यथार्थं वदन्तु आनन्दं प्राप्तवन्तो वा दुःखं प्राप्तवन्तो वा इति यथार्थं वदन्तु किन्तु एकः महोदयः तां मां प्रति तथा उक्तवान् मम मुखप्रीत्या मम मुखं दृष्ट्वा तथा उक्तवान् अतः लघुः तस्य कृते आशीर्वचनं भवतु इति उद्देशः किन्तु न्यायशास्त्रमपि पठितुम् अत्र सन्ति इत्युक्ते अहम् अत्यन्तम् आश्चर्यं प्राप्तवान् अतः शास्त्रस्य संरक्षणमपि करणीयं भवताम् अहमेकं महोदयं पृष्टवान् शास्त्रस्य संरक्षणानन्तरं मया मम ज्ञानम् अधिकम् आवश्यकम् अहं पठनमेव करोमि संस्कृतसम्भाषणं किमर्थं कार्यं किमर्थं कार्यं न कर्तव्यं तर्हि इदानीम् अहं तं पृष्टवान् भवान् न्यायशास्त्रं पठति किमर्थं न्यायशास्त्रं पठति इति पृष्टवान् मोक्षार्थं न्यायशास्त्रं पठति मोक्षार्थम् अन्यानि बहूनि शास्त्राणि सन्ति गौतममहर्षिरेव स्वयं तत्र निर्णयं कृतवान् किमर्थं न्यायशास्त्रं पठति मोक्षार्थं बहु ग्रन्थाः सन्ति गच्छतु तत्र उपनिषदः सन्ति इति उक्तवान् अतः वयं किन्तु केवलम् उपनिषदः वेदान्तम् इत्येव ज्ञातुम् आगताः वयम् अत्र केचन जनाः भक्ताः न्यायशास्त्रं पठित्वा अनन्तरं वेदान्तशास्त्रमपि वयं पठितुम् इच्छामः इति केचन अत्र सन्ति किन्तु न्यायशास्त्रं यदि सम्यक् पठन्ति पुनः वेदान्तिनः भवितुं नार्हन्ति कारणं किमित्युक्ते ब्रह्मसत्यं जगन्मिथ्या इति वदति न्यायशास्त्रं किं वदति ब्रह्मसत्यं जगदपि सत्यं सप्तपदार्थज्ञानम् आवश्यकं केवलम् आत्मपदार्थज्ञानं नावश्यकम् इति सप्तपदार्थानामपि ज्ञानम् आवश्यकम् इति अन्यत् वदति अतः किन्तु वयम् अत्र न्यायशास्त्रपठनं कुर्मः कारणं किमित्युक्ते काणादं पाणिनीयञ्च सर्वशास्त्र उपकारकम् यदि एकैकभाषा पृथिव्याम् इदानीं वर्तते धैर्येण वयं वदामः व्याकरणस्य प्राधान्यं ददाति एकमेव एका एव भाषा सा भाषा आङ्ग्लभाषायाः व्याकरणप्रियत्वं नास्ति पूर्वं यू इत्युक्ते अक्षरत्रयं लिखन्ति स्म वै वो यू इदानीं तथा नास्ति केवलं युकारः इदानीं तदनन्तरं तदपि न भवति केवलम् एवम् इदानीम् ईतः एवं कुर्वन्ति युकारम् इदानीं तदपि कृत्वा एवं करिष्यन्ति आगामिकाले नाम मनुष्यः अलसाः सन्ति इत्युक्ते व्याकरणे श्रद्धां न कुर्वन्ति इत्यर्थः ये अलसाः भवन्ति ते व्याकरणे श्रद्धां न कुर्वन्ति ये अलसाः न भवन्ति ते व्याकरणे श्रद्धां कुर्वन्ति भवन्तः अतीव पुण्यात्मानः अहं भारतदेशेपि दृष्टवान् अत्रापि दृष्टवान् अत्र भवतां प्रयत्नः महान् अस्ति कथमस्ति इत्युक्ते व्याकरणशुद्धभाषया एव भाषणं करणीयमिति व्रतमस्ति भवतां वयं तु अभ्यासवशात् कथमपि किमपि वदामः संस्कृतेन वदामः इति अस्माकं दार्ढ्यमस्ति किन्तु भवतां दार्ढ्यं तथा नास्ति व्याकरणशुद्धमेव भाषणं कुर्मः इति बुद्धियुक्तं चिन्तनमस्ति अतः भवतां शक्तिः अधिका अस्ति इति अहं चिन्तयामि एषा एता शक्तिः अत्रैव समाप्ता भवतु वा पुत्राणाम् आवश्यकं वा आवश्यकं वा ऊ इति वदन्ति शिरः कम्पनं कुर्वन्ति अमेरिका पठति वाचा वदन्तु न्यूनातिन्यूनम् आम् इति वदन्तु अतः वयं भाषणं कर्तुं यथा सिद्धाः तथा भाषणं करणीयम् इत्युक्ते पुत्रस्य शिक्षणं दातव्यं वा पुत्रस्य एकस्य शिक्षणं करोति सः अमायकतया अहं गच्छामि इत्युक्ते तस्य मित्राणि किं भवति अतः पुत्रमाहूय पुत्रेण सह तस्य मित्राणि अपि आनयतु इत्युक्त्वा पार्श्वगृहस्थाः न भवन्ति विंशतिमीलगृहस्थः मित्रं भवति तस्य बालकस्य अतः तस्य माता पित्रोः कृतेपि किञ्चित् प्रेरणं कर्तव्यम् अतः अत्रत्य देशजनानां कृतेपि प्रेरणं कर्तुम् अहमेकम् उपायम् उक्तवान् सः उपायः कः इत्युक्ते नाम्नां सर्वेषां संस्कृतीकरणं प्रातः एकं नाम दर्शितवान् किमिति सान् फ्रान्सिस्को इत्युक्ते प्राणशिरस्करिषिः शान्ता मौनिका मौनिका
शांता मौनिका संस्कृत पदं तत् अतः एवम् अत्रापि नयागरा इत्यस्ति नयागरा एष यागस्थानं यागस्थानेन न भाति इत्यर्थः अत्र जलमस्ति यागस्य रा गतिः न अत्र अस्ति अत्र जलमस्ति इत्यर्थः अत्र जले स्नानादिकं कर्तुम् अनुमतिः नास्ति समुद्रे स्नानं कर्तुं शक्नुवन्ति किन्तु नयागरा जलपाते स्नानं कर्तुं शक्नुवन्ति केवलं द्रष्टुं शक्नुवन्ति अतः अवभृतस्नानं कृत्वा यागं कृत्वा अत्र स्नानं कर्तुं वयं गच्छामः तर्हि न भवति एवम् अतः एतादृशपद्धति अतः न यागरा यागस्य यागः राति प्रकाशते अत्र इति यागरा एषा न यागरा यागस्थानं तु न दर्शनस्थानम् इत्यर्थः एवं रीत्या नूतननूतननामानि नाम्नां व्युत्पत्तिमपि वदामः तर्हि व्याकरणं पठित्वा व्युत्पत्तिं वदामः जनैः प्रचारमपि कारयामः नो चेत् वयमेव नामानि कृत्वा वयमेव आनन्दं प्राप्नुमः अत्र जनाः आनन्दं प्राप्नुवन्ति अतः एतादृशी व्युत्पत्तिः अत्रैव लभ्यते वयं संस्कृतम् अधीत्य संस्कृतव्याकरणमपि अधीत्य तस्य सम्यक् शुद्धिमपि व्याकरणशुद्धं शुद्धां व्युत्पत्तिमपि उक्त्वा अत्र जनानां कृते आश्चर्यजनकं विषयं रचयामः तर्हि भारतदेशे गौरवं भवति केवलं वयमेव परस्परं भाषणं कुर्मः कथम् अतः शतशः सहस्रशः संस्कृतकार्यकर्तारः अस्माभिः कर्तव्यः संस्कृतकार्यकरणं संस्कृतजनानां कृते प्रेरणं कथं वा शक्तिर्भवति सङ्घे शक्तिः वा कलौयुगे असङ्घे शक्तिर्वा पश्यन्तु एकवारं पृष्ठतः पश्यन्तु पुरतः जनाः पृष्ठतः जनाः पुरतः कति सन्ति भवतां पुरतः भवतां पृष्ठतः बहवः सन्ति खलु एते सर्वेपि आगच्छन्ति कार्यार्थम् अतः वयं अन्ये आगच्छन्ति वा न इति पश्यन्तु प्रथमं पुरतः गच्छन्ति यदि वयं पुरतः प्रथमं पदनिक्षेपणं कुर्मः अस्माकं पृष्ठतः बहवः जनाः आगच्छन्ति तदर्थं किं कर्तव्यम् अस्माभिः अग्रे गन्तव्यम् अतः अस्माभिः किं किं कर्तव्यं संस्कृतमित्राणि वयं संस्कृतमित्राणि वयं संस्कृतभवनानि वयं संस्कृतभवनानि वयं वयं संस्कृतग्रामाः वयं संस्कृतग्रामाः संस्कृतनगराणि वयं संस्कृतनगराणि वयं संस्कृतदेशावयं संस्कृतदेशावयं एतादृशपुस्तकप्रचारणेन संस्कृतकोशावयं संस्कृतकोशावयं संस्कृत अस्माकं धनं संस्कृतपुस्तकानां भवति नो चेत् अस्माकं कोशः संस्कृताय भवति चेत् तत् उत्तमं धनं भवति अतः संस्कृतग्रन्थानां कृते धनविनियोगः अपि भवति चेत् उत्तमं खलु अतः संस्कृतमित्राणि वयं संस्कृतमित्राणि वयं संस्कृतभवनानि वयं संस्कृतभवनानि वयं वयं संस्कृतग्रामाः संस्कृतनगराणि वयं संस्कृतनगराणि वयं संस्कृतदेशा वयं संस्कृतदेशा भारतदेशः संस्कृतः इति न यत्र यत्र वयं निवसामः तत्र तत्र देशं वयं संस्कुर्मः यदि देशस्य संस्कारं वयं न कुर्मः पूर्वं विवेकानन्दः आगतः तदानीं भारतीयजनाः अधिकाः नासन् नासन् वा आसन् वा नासन् किन्तु सः एक एव आगत्य सर्वानपि आङ्ग्लजनान् संस्कृतप्रीतिमतः कृतवान् इदानीं वयं कति आगच्छामः अत्र लक्षशः आगच्छामः विवेकानन्दः मार्गं दर्शितवान् इति कृत्वा विवेकानन्ददेशात् आगतः इति कृत्वा अस्माकं कृते गौरवं ददति वयं संस्कृतं न पठामः व्याकरणं न पठामः व्याकरणं पठित्वा पठन् पाठयन् सः दिवङ्गतः विवेकानन्दः वयं तु एकस्यापि कृते अस्माकं संस्कृतिं न बोधयामः एकस्यापि कृते अस्माकं संस्कृतभाषामपि अत्रत्यानां कृते न बोधयामः तर्हि अस्माकं कार्यं किं भवति
भारतदेशीय जनाः अपि लक्षशः सन्ति अत्र अनागताः जनाः कियत् कार्यम् अस्ति केवलं संकल्पमात्रेण कार्यं भवति वा उद्यमः कर्तव्यः वा उद्यमेन हि सिद्ध्यन्ति वा कार्याणि मनोरथैः सिद्ध्यन्ति वा तपः करोमि मम तपः फलं ददाति सर्वेपि संस्कृतज्ञाः भवन्तु सर्वेपि संस्कृतज्ञाः भवन्तु भवान् पठतु भवती पठतु अहं तु तपः करोमि इत्युक्ते भवति वा न भवति अतः कार्यं कर्तव्यं संस्कृतमित्राणि वयं संस्कृतमित्राणि वयं संस्कृतभवनानि वयं संस्कृतभवनानि वयं वयं संस्कृतग्रामाः संस्कृतनगराणि वयं संस्कृतदेशावयम् संस्कृतकोशावयम् संस्कृतभूषावयम् संस्कृतभूषावयम् संस्कृतवाङ्मयावयम् वयं संस्कृतस्य कृते वयं संस्कृतस्य कृते किमपि किं न करवामः स्वयं संघटितशक्त्या सिद्धिमत्र रचयामः चरत् संस्कृता वयं स्फुरत् संस्कृता वयं लसत् संस्कृता वयं हसत् संस्कृता वयं वदत् संस्कृता वयं नदत् संस्कृता वयं शासनसभासु एवं कुर्मः संस्कृतेन इत्यर्थः अमेरिकायामपि इदानीमेव कुर्मः अमेरिका शासनसभा प्रारम्भसमये अस्माकं मन्त्रं पठन्तः सन्ति अतः अस्माकं लघुजयः अस्ति किन्तु महान् अपजयः अस्ति तत् कुत्रापि न वदामः अतः तस्य कृते कार्यम् अस्माभिः कर्तव्यम् अतः चरत् संस्कृता वयं स्फुरत् संस्कृता वयं लसत् संस्कृता वयं हसत् संस्कृता वयं वदत् संस्कृता वयं नदत् संस्कृता वयं संस्कृता वयं जयत् संस्कृता वयं वयं संस्कृतस्य कृते किमपि किं न करवामः स्वयं संघटितशक्त्या सिद्धिमत्र रचयामः एवं संकल्पं कुर्मः तर्हि अवश्यम् अस्माकं भारतदेशः विश्वस्य गुरुः पूर्वमपि अभवत् इदानीमपि भवति आगामिकालेपि भविष्यति तदर्थम् एवं लघु प्रतिज्ञां कुर्मः भाषणं संस्कृतेन अस्तु संस्कृते नास्तु इत्युक्ते पुनः संस्कृते नास्तु इति चिन्तयन्ति अतः तथा मास्तु भाषणं संस्कृतेन अस्तु भाषणं संस्कृतेन अस्तु सन्धिः अस्ति अतः नास्तु इत्येव अतः वक्तव्यं किन्तु तेनास्तु इति वदन्ति भाषणं संस्कृतेनास्तु संस्कृतिर्भारतीयताम् अस्माकं संस्कृतिः भारतीया एव भवेत् संस्कृतिर्भारतीयताम् सङ्गतैर्भारतैर्भूयात् यदि अत्रत्याः जनाः अपि
अत्र दीक्षां स्वीकृतवन्तः कृष्णप्रियाः सन्ति एतादृशाः जनाः धर्मार्थं ज्ञानार्थं भारतदेशः शरणमिति मत्वा कृष्णदीक्षां स्वीकृतवन्तः एतावन्तः बहवः सन्ति अतः भारतैः सङ्गतः भा ज्ञानं भा धर्मः तादृशजनैः सह अस्माकं सङ्गतिः सर्वदापि भवतु भार सङ्गतिर्भारतैर्भूयात् मरणं भारते भवेत् अत्र मरणानन्तरं संस्कारः भवति वा न भवति वा तत्र तु संस्कारः भवति मरणं भारते भवेत् इत्येवं वयं चिन्तयामः तदर्थम् अस्माकमपि बालकान् बालिकाः अपि प्रतिवर्षम् एकवारं वा भारतदेशं प्रति नयनानयनं कुर्मः तदर्थमपि संस्कृतेन तत्र भाषणं कुर्मः तर्हि भारतजनाः अपि आश्चर्यं प्राप्य अमेरिकाजनाः उक्तवन्तः इति कृत्वा संस्कृत अध्ययनं करिष्यन्ति अमेरिकाजनाः उक्तवन्तः इति कृत्वा इदानीम् आङ्ग्लाध्ययनमेव जीवनमिति चिन्तयन्ति भवन्तः वयं सर्वेपि प्रतिवर्षमेकवारं गत्वा संस्कृतेनैव जीवनमस्ति वयं संस्कृतमेव पठामः संस्कृतेन जानीमः संस्कृतेन व्यवहारं कुर्मः संस्कृतेन शास्त्राणि प्रसारयामः इति वयं तत्र पुनः गत्वा इदानीं विवेकानन्दवत् भारतदेशं गत्वा वयं